हरि ओम्। नमः सर्वेभ्यः। भवतां सर्वेषाम् अपि श्रीमद्भगवद्गीतायाः अस्य वर्गस्य द्वितीये दिने भवतां स्वागतम्। ह्यस्तनकक्षायां वयं महाभारतस्य परिचयं प्राप्तवन्तः, तथा भगवद्गीतायाः अपि परिचयं वयं प्राप्तवन्तः। पुनः वेदान्तवाङ्मये तत्र भगवद्गीतायाः स्थानं किं, पुनः तत्र भगवद्गीतायां कः विषयः अस्ति इति वयं स्थूलतया वयं दृष्टवन्तः। पुनः वयम् अग्रिमासु कक्षासु वयं तत्र स्पष्टं तत्र विषयज्ञानं प्राप्तुं शक्नुमः। पुनः दर्शनं नाम किं, दर्शनस्य लक्षणानि कानि, पुनः तत्र दर्शनस्य उदाहरणानि, प्रसिद्धानि कानिचन उदाहरणानि वयं दृष्टवन्तः ह्यः। तथा वयं समापितवन्तः। अद्य पुनः एकवारम् अत्र किञ्चित् स्प्रष्टुम् इच्छामि। अत्र प्रस्थानत्रयं नाम किं, तत्र के अंशाः भवन्ति इत्यपि वयं ह्यः दृष्टवन्तः। अत्र लघु स्पष्टीकरणम् अपेक्षितं भवति। अत्र पुराणानि स्मृतयः एतद्द्वयमपि भिन्नं भवति। पुराणानि भिन्नानि, स्मृतयः भिन्नानि। परन्तु अत्र वेदान्तः, उपनिषदः, ज्ञानकाण्डम् इति त्रीणि नामानि इति सन्ति इति कारणेन तत्र त्रयः अंशाः सन्ति इति नास्ति। तत्र एकः एव भागः, तस्यैव भागस्य इमानि अपराणि नामानि भवन्ति। स एव भागः वेदस्य अन्ते भवति इति कारणेन वेदान्तः इति उच्यते। पुनः तत्र तस्मिन् सः एव भागः उपनिषदः तत्र सन्ति इति कारणेन स उपनिषदः इति उच्यन्ते। पुनः तत्र विषयः ज्ञानम् इति विषयः तत्र वर्तते इति कारणेन ज्ञानकाण्डम् इत्यपि उच्यते। अतः तत्र प्रस्थानत्रये एते त्रयः अथवा त्रीणि प्रस्थानानि भवन्ति इति ज्ञातवन्तः। अत्र प्रमुखतया तत्र पृथक्तया तत्र नामानि भवन्ति। अत्र वेदान्तभागप्रस्थानं यदस्ति तस्य नाम श्रुतिप्रस्थानम् इत्यपि उच्यते। अत्र वेदान्तम्, उपनिषदः अथवा ज्ञानकाण्डम् अथवा श्रुतिप्रस्थानम् इत्यपि उच्यते। यतः तद् श्रुतेः भागः इति कारणेन श्रुतिप्रस्थानम् इति उच्यते। तथा श्रीमद्भगवद्गीता इत्येतत्तु स्मृतिप्रस्थानम् इति उच्यते। पुनः ब्रह्मसूत्राणि न्यायप्रस्थानम् इति उच्यते। तत्र तर्कः विद्यते, अतः तत्र तद् न्यायप्रस्थानम् इति उच्यते। तदेकम् अहं स्पष्टीकर्तुम् इष्टवान्। तथैव अग्रे वयं दर्शनानि वयं दृष्टवन्तः। प्रसिद्धानि एव दर्शनानि अत्र उपस्थापितानि। पुनः तत्र शुद्ध अद्वैतम् एवं भिन्नानि मतानि, भिन्नदर्शनानि अपि सन्ति। तानि अपि अत्र एतादृशमेव तेषामपि विवेचनं करणीयम् अस्माभिः। अस्तु, इदानीम् अद्य वयम् अद्यतनपाठं प्रति गच्छामः। अस्तु, यः कश्चन प्रश्नः आसीत् भगवद्गीतायाः पठनस्य अथवा अध्ययनस्य प्रयोजनं किं, किमर्थं भगवद्गीता इति प्रश्नः आसीत्। यदा वयं शास्त्रं किमपि वयं पठामः अथवा यः कोऽपि ग्रन्थः अस्माभिः पठ्यते, तत्र अनुबन्धचतुष्टयम् इति अस्माभिः श्रुतं स्यात्। अनुबन्धचतुष्टयं नाम तत्र चत्वारः विषयाः अध्ययनात् पूर्वम् अस्माभिः ज्ञातव्याः भवन्ति। अत्र कः अधिकारी, पुनः कः विषयः वर्तते ग्रन्थे, पुनः तत्र प्रयोजनं किं, विषयस्य प्रयोजनं किं, पुनः कः सम्बन्धः वर्तते, इत्युक्ते अधिकारिविषययोः सम्बन्धः तथा विषयलक्ष्ययोः सम्बन्धः कः, एवं सम्बन्धः, एवं चत्वारः अंशाः तत्र प्रथमम् आदौ अस्माभिः पठ्यन्ते। एतादृशमेव लघुसिद्धान्तकौमुद्याम् अपि अस्माभिः दृष्टम्। तथैव अत्र गीताशास्त्रे अपि अनुबन्धचतुष्टयं वर्तते। तत्र प्रयोजनमिति किञ्चित् अस्ति, तेन तत्र प्रयोजनज्ञानं भवति। परन्तु तत्र गीताशास्त्रम् इत्यत्र गीता अध्ययनं भवति, परन्तु गीतायाः अन्तः आत्मतत्त्वविचारः अपि भवति। अत्र आत्मतत्त्वविचारे अनुबन्धचतुष्टयं भिन्नं भवति। आम्, अतः यदा वयं गीता अध्ययनवेलायाम् आत्मतत्त्वविचारस्य पाठः भवति, तदानीं विस्तरेण वयं
अनुबन्धचतुष्टयस्य विषयं वयं पश्यामः। अधुना अत्र किं क्रियते, स्थूलतया अत्र भगवद्गीतायाः प्रयोजनं किम् इति वयम् अवगच्छामः। अस्तु, आदौ अत्र अद्य कश्चन विचारः अस्माभिः करणीयः भवति। सो यदा यदा एतादृशविचारः भवति, श्रवणं भवतु, तथैव श्रवणेन तत्र किञ्चित् चिन्तनमपि भवतां भवतु। यदा तत्र केवलं श्रवणं भवति चेत् सः विचारः इति न उच्यते। यत्र श्रवणेन तत्र तदनुगुणं तत्र चिन्तनं यदि भवति, सः विचारः भवति। अस्तु, अद्य किञ्चित् तत्र विचारं कुर्मः। अत्र प्रथमं वयं जीवस्य विषये किञ्चित् चिन्तनं कुर्मः। कः जीवः इति। अत्र जीवः इत्यत्र शब्दविवरणं पश्यामश्चेत् यत् जीवति सः जीवः इति उच्यते। इत्युक्ते यस्य जन्म भवति, पुनः यस्य जीवनं वर्धनं तत्सर्वं भवति, पुनः यस्य मरणं भवति, सः जीवः इति उच्यते। अतः वयं सर्वे अपि जीवाः, पुनः अन्ये जन्तवः अपि जीवाः, पुनः एवं जीवलक्षणं जीवाः के इति वयं जानीमः। अत्र एतेषु जीवेषु कः जीवः, अथवा मया जीवः इति एकवचनप्रयोगः क्रियते, परन्तु यः जीवसमूहः इति स्वीकर्तुं शक्नुमः। यत्र यत्र मया एकवचनप्रयोगः क्रियते तत्र बहुवचनं एतादृशं जीवसमूहः इति स्वीकर्तुं शक्यते। सो अत्र एतेषु जीवेषु कः जीवः श्रेष्ठः अथवा श्रेष्ठतमः, एतद् वयं जानीमः। अत्र आधुनिकैः वैज्ञानिकैः अपि उच्यते, अत्र मनुष्यः जीवेषु श्रेष्ठतमः इति उच्यते। पुनः शास्त्रे अपि क्वचित् दृश्यते, यथा जन्तूनां नरजन्म दुर्लभम् इति। अतः मनुष्यस्य श्रेष्ठतमता वर्तते इति ज्ञायते। अत्र पुनः किञ्चित् चिन्तनं कुर्मः। किमर्थं मनुष्यस्य श्रेष्ठतमता, इत्युक्ते किमर्थं मनुष्यः श्रेष्ठः भवति अन्येभ्यः जीवेभ्यः? अत्र किञ्चित् चिन्तनं कर्तुं शक्नुमः वा? यदि उत्तरं जानन्ति चेत् अत्र चाट् मध्ये अपि स्थापयितुं शक्नुवन्ति। एतद् वयं आबाल्यात् प्रायशः वयं पठितवन्तः, कथं मनुष्याः अन्ये जन्तुभ्यः भिन्नाः भवन्ति। एतद् वयं दृष्टवन्तः। अत्र बुद्धिः अत्र भवति, पुनः तत्र विवेचनशीलः भवति मनुष्यः, अतः विशिष्टः भवति इत्येतद् वयं दृष्टवन्तः। विवेचनशीला बुद्धिः मनुष्यस्य भवति इति विशेषः तत्र। परन्तु अन्यथा यत् सर्वम् अन्यैः जीवैः क्रियते तत्सर्वम् अस्माभिः अपि क्रियते। अतः तत्र विशेषः न कोऽपि अस्ति, परन्तु अत्र विशेषः बुद्धिः विशिष्टा वर्तते इत्येव विशेषः अत्र। तया विवेचनशीलया बुद्ध्या किं भवति इति एकवारं चिन्तनं कुर्मः। तेन अस्माकं लाभः भवति वा अथवा अस्माकं बाधः भवति वा इति चिन्तनं किञ्चित् कुर्मः। आदौ पश्यामश्चेत् अत्र विवेचनशीला बुद्धिः, इयं बुद्धिः कथं कार्यं करोति, सर्वं पश्यति, दृष्ट्वा अग्रे किं भविष्यति इत्यस्य ऊहनं कर्तुम् अस्याः बुद्धेः शक्तिः भवति। इदानीं प्रतिवर्षं कस्मिंश्चित् मासे वृष्टिः भवति इति चिन्तयन्तु। तत्र बुद्धिशक्तिः भवति। बुद्धिः स्वयं तत्र कार्यं कृत्वा, अस्तु तर्हि अग्रिमवर्षे अपि अस्मिन् मासे वृष्टिः भवितुम् अर्हति इति चिन्तयति। एवं यद्यत् जातानुगुणं तत्र अग्रे भविष्यतः चिन्तनं बुद्ध्या भवति।
इदानीं वृष्टिः भवति इति चिन्तनं भवति। सो एकवारं द्विवारं मनुष्यस्य ज्ञानम् अभवत् वृष्टिः भवति इति। वृष्टिः भवति चेत् अत्र जीवस्य कष्टं भवति। अतः जीवः किं करोति? अस्तु, प्रतिवर्षम् अस्मिन् मासे वृष्टिः भवति, अतः अग्रिमवर्षे अपि अस्मिन् मासे वृष्टिः भविष्यति, अतः तन्निमित्तं मम सिद्धता भवतु इति काचित् सिद्धता तेन जीवेन भवति। कथं? लघु गृहनिर्माणं वा अथवा उन्नतस्थाने गृहनिर्माणं वा तादृशं किमपि तादृशकार्येषु तस्य बुद्धिः प्रसक्तः भवति। अतः अग्रिमवृष्टिः यदा भवति तदानीं तेन जीवेन सुखम् अनुभूयते। अतः अत्र बुद्धेः कार्यं किं? किञ्चित् पूर्वं चिन्तयित्वा अग्रे भविष्यतः दुःखस्य निवारणं कथमपि बुद्ध्या क्रियते। वस्तुतः तथैव भवति। पुनः यदि लघुगृहं निर्मितं भवति, पुनः तत्र अस्तु वृष्टिकाले अहं लघुगृहे एव उपविशन् अस्मि, इदानीं किञ्चित् बृहत् गृहम् अस्ति चेत् अहम् अटामि, अतः पृष्ठौ अपि मया अटितुं शक्यते, अतः अहम् इतः परम् अग्रे बृहत् गृहं निर्मामि अग्रिमवृष्टेः पूर्वम् इति चिन्तयित्वा पुनः गृहस्य विस्तीर्णता क्रियते। एवमेव बुद्धिः कार्यं करोति। अतः यत्र यत्र तद्बुद्धिः पूर्वं किमपि जातम् इति दृश्यते बुद्ध्या, तस्य तेन दुःखं भवति चेत् तस्य दुःखनिवारणं कथं करणीयम् इति अग्रे चिन्तयिष्यति बुद्धिः। तेन पुनः तत्र किं करणीयं तदनुगुणं कार्यं करोति, अथवा कार्यं कर्तुं प्रेरयति कथमपि। सो एवं बुद्धि विषयः भवति। अत्र पश्यामश्चेत् शुनकः अस्ति चेत् शुनकस्य इयं बुद्धिः नास्ति। यदि वृष्टिः भवति चेत् वृष्टिवेलायां तस्य दुःखं भवति, तस्मिन् समये यत्र स्थानं तेन प्राप्यते तत् स्थानं प्रविशति, स्वरक्षणं करोति, पुनः बहिरागच्छति वृष्टेः परं, यथा पूर्वम् अटनं कर्तुम् आरम्भं करोति। परन्तु शुनकः न चिन्तयति अस्तु अत्र वृष्टिः भवति चेत् अग्रिमवृष्टिः भवति चेत् मया तत्रापि तदानीमपि सुखेन भवितव्यम् इति सः शुनकः न चिन्तयति, परन्तु मनुष्यः चिन्तयति। अतः अयं मुख्यः भेदः भवति। सो एवं अधुना यत् सर्वम् आविष्कृतं वर्तते, अत्र गृहनिर्माणशास्त्रं भवतु, आविष्करणं भवतु, एवं यत् सर्वम् अस्माभिः निर्मितं भवति तत् सर्वम् अपि अत्र बुद्धेः कारणात् एव तत् सर्वं जातम्। अतः एतत् सर्वं पुनः किमर्थं जातं वर्तते? वस्तुतः सुखार्थमेव भवति। सुखेन जीवनं यापयितुं, कष्टं निवारयितुं बुद्धेः तत्र कारणं भवति। अतः अस्माकं जीवनम् उन्नतं भवति गच्छता कालेन। एवं क्रमः भवति। परन्तु इदानीं पश्यामः चेत् यथा पक्षिणः शतवर्षेभ्यः सहस्रवर्षेभ्यः पूर्वं यथा नीडनिर्माणं कृतवन्तः पक्षिणः, तथैव अधुना अपि नीडनिर्माणं तैः पक्षिभिः तथैव अधुना अपि क्रियते। परन्तु मनुष्यैः तथा न। शतवर्षेभ्यः पूर्वं गृहनिर्माणं यथा आसीत् तथा अधुना नास्ति। अतः मनुष्ये विद्यमानायाः विवेचनशीलया बुद्ध्या तत्र किञ्चित् प्रयोजनमस्ति, तेन लाभः अपि भवति, सुखजीवनमपि भवति, तत्र सन्देहः नास्ति। अतः एतत् सर्वं अत्र अन्यजीवेभ्यः अस्माकं मनुष्यजीवस्य लाभः भवति बुद्ध्या। पुनः तयैव बुद्ध्या दुःखमपि भवति इति ज्ञेयम्। इदानीं यत् सुखम् अस्माभिः प्राप्तं तत् सुखं शुनकैः वा मार्जारैः वा अन्यैः जीवैः न प्राप्यते। यदि वृष्टिः भवति चेत् तस्मिन् काले कष्टम् अनुभवति, पुनः बहिरागत्य तद् विस्मृत्य अन्यत् कार्यं करोति। परन्तु वयं सुखं अथवा वयं तद् बुद्ध्या वयं सुखं प्राप्नुमः, तथैव दुःखमपि वयं प्राप्नुमः। कथं प्राप्नुमः इति चिन्तनं कुर्मः किञ्चित्। इतोपि स्पष्टतया अवगन्तुम् एतद् उदाहरणं बहुभिः अत्र दीयते। किम् उदाहरणम्? इदानीम् अस्माभिः सर्वैः ज्ञायते जातस्य सर्वस्य अपि मृत्युः भवति इति।
इदानीं मृत्युः सर्वस्यापि भवति चेत् अस्माकमपि भवति। तर्हि बुद्धिः स्वयं चिन्तयति, ओहो मृत्युः इति किञ्चित् कष्टम् अग्रे अवश्यं सर्वेषां भवति, मम अपि भवति इति चिन्तयति। परन्तु तत्र निवारणार्थं कोऽपि उपायः अस्ति वा? यथा गृहनिर्माणमेवत् तत्र उपायः नास्ति। परन्तु मृत्युः अवश्यं भवति एव। अतः मृत्युवेदना तु भवत्येव, परन्तु तत्र उपायः न कोऽपि विद्यते। अतः बुद्धिः किं करोति, अथवा बुद्धिः न, अत्र मनुष्यः किं करोति, तस्मात् पूर्वमेव यदा मृत्युः भवति तस्मात् पूर्वमेव 10 वर्षेभ्यः पूर्वमेव सः तस्य चिन्तनं कर्तुम् आरम्भं करोति। अतः तत्र उपायः नास्ति इति कारणेन तस्य भयमपि जायते। सो यद् भयम् अनेन मनुष्येण प्राप्तम् अधुना, अत्र मृत्युं दृष्ट्वा पूर्वमेव यद् भयम् एतेन अनुभूयते तद् भयम् अन्यैः जीवैः न अनुभूयते। परन्तु अन्येषां जीवानामपि मृत्युः भवति एव, परन्तु मृत्युकाले एव तस्य कष्टं भवति। तावत् पर्यन्तं क्षणपूर्वपर्यन्तं सः जीवः विना चिन्तनं स्वकार्यं करोति, शुनकः वा किमपि भवतु। परन्तु मनुष्यः तथा नास्ति, मृत्युवेदनामपि अनुभवति, ततः पूर्वं मृत्युवेदना भवति इति चिन्तयित्वा तेन भयमपि अनुभवति। एतत् किञ्चित् विशिष्टं भवति। एतत् कष्टं वस्तुतः एतत् कष्टं सः जीवः अनुभवति। किमर्थं? पुनः बुद्ध्या एव अनुभवति। किमर्थम्? अग्रे एतत् भविष्यति इति चिन्तयित्वा एतादृश कष्टम् अनुभवति सः मनुष्यः। इदानीं वयं भगवद्गीतां स्वीकुर्मश्चेत् तत्र अर्जुनं वयं स्वीकुर्मः। अर्जुनस्य स्थितिः का अस्ति? अत्र अर्जुनस्य स्थितिः तादृशी एव स्थितिः अस्ति, यत् या स्थितिः अधुना अस्माभिः चर्चिता सा एव स्थितिः अर्जुनस्यापि अस्ति। अत्र भयम् इति अस्माभिः दृष्टं। भयम् इत्येतत् अन्यैः भयं सर्वेषां भवति, परन्तु एतत् अधिकभयम् अस्माभिः अनुभूयते प्रथमं। तथा अर्जुनैः किम् अनुभूयते? अर्जुनेन किम् अनुभूयते? अर्जुनेन तत्र शोकः अनुभूयते। कथम्? अर्जुनस्य बुद्धिः तत्र कार्यं करोति। तेन बुद्ध्या किं ज्ञाप्यते अर्जुनम् इति चेत्, युद्धं भविष्यति, युद्धे अहं वीरः अस्मि, तत्र अतिविश्वासः वा भवति किमपि भवति, तत् त्यजामः। सः किं चिन्तयति? युद्धं भवति, युद्धे मम जयः अवश्यं भवति। यदि मम जयः भवति चेत् तत्र शत्रुनाशः भवति। तर्हि शत्रुनाशः भवति चेत् शत्रुपक्षे विद्यमानयोः भीष्मद्रोणयोः मरणमपि भवति। परन्तु इमौ द्वौ अपि मम प्रियतमो वर्तेते इति तयोः मरणे सः शोकम् अनुभवति। अतः शोकः इति कश्चन भावः तस्य मनसि भवति। यथा पूर्वम् अस्माभिः भयं दृष्टं, तथैव अत्र अर्जुनेन अत्र शोकः अनुभूयते। अत्र शोकः अपि वस्तुतः अग्रे किञ्चित् भविष्यति इति चिन्तयित्वा तेन अत्र अर्जुने अथवा अर्जुनस्य मनसि अयं भावः जायते। अतः अत्र शास्त्रे किम् उच्यते? एतादृशभावाः केचन सन्ति, यथा भयं, शोकः एवं भावाः सन्ति। एते भावाः शास्त्रे संसारपदेन व्यवह्रियते। अत्र संसारो नाम एतादृश मनसि ये भावाः, अत्र मनोभावाः ये भवन्ति, ते भावाः संसारशब्देन अत्र व्यवह्रियते। इतोपि विस्तरेण वयं पश्यामश्चेत् अत्र कीदृश संसारः भवितुम् अर्हति चेत् कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यः, एते सर्वे अपि प्रायशः अत्र मानसतापः इति उच्यते। अतः एतदपि संसारः इति नाम्ना व्यवह्रियते। पुनः यदा संसारः भवति अवश्यं
दुःखमपि भवति इति ज्ञेयम्। अतः यदि जीवः अत्र मनुष्यः कश्चन भवति अत्र अवश्यं तस्य आदौ तस्य मनसि अथवा तस्मिन् अवश्यं संसारः अवश्यं भवति, तेन अवश्यं तस्य कष्टम् अवश्यं भवति इति ज्ञेयम्। पुनः अन्ये अपि केचन संसाराः सन्ति, अहङ्कारः, रागः, द्वेषः, शोकः, भयम्, ईर्ष्या, दर्पः, अस्मिता, तृष्णा इत्येवम्। So these are all, a state of mind because of which we experience the pain. Okay, so अत्र मुख्यः विषयः संसारशब्दपरिचयः एव अत्र मुख्यः विषयः. So thank you all for watching this video online. If you like this, please like and share this video with others. So if you're interested to join this live session, please you can register for the course and you can join the live sessions and ensure that you meet the prerequisites of this course. So hope this video is helpful and thank you all. Let us meet in the next session. Dhanyavadaha.